गुरवे नमः। ओम तदेव लग्नं सुदिनं तदेव ताराबलं चंद्रबलं दैवबलं विद्याबलं लक्ष्मीपते तेऽङ्घ्रिकस्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दिवरश्यामो हृदयस्थो जनार्दनः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। यत्र योगीश्वर कृष्णो पार्थो धनुर्धरः तत्र श्रीर्विजयो ध्रुवा तिर्ममः। ओम श्री लक्ष्मीनारायणाभ्या नमः। उमामहेश्वराभ्या नमः। शचीपुरन्दराभ्या नमः। अरुन्धती वसिष्ठाभ्या नमः। ग्रामदेवताभ्यो नमः। कुलदेवताभ्यो नमः। श्रीमातापितृभ्यो नमः। सर्वेभ्यो महाजनेभ्यो नमः। आगमर्थं तु देवानां गमनार्थं तु राक्षसं कुरु घण्टारवं तत्र देवताह्वानलाञ्छनम्। ओम बोधिपब्रह्मरूपेण सर्वेषां हृदि संस्थः।